अथैतदप्यशक्तोऽसि। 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 कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागम्। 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 ततः कुरु यतात्मवान्। ततः कुरु यतात्मवान्। ततः कुरु यतात्मवान्। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागम्। ततः कुरु यतात्मवान्। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागम्। ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात्। श्रेयो हि ज्ञानमभ्यासात्। श्रेयो हि ज्ञानमभ्यासात्। ज्ञानाध्यानं विशिष्यते। ज्ञानाध्यानं विशिष्यते। ज्ञानाध्यानं विशिष्यते। ध्यानात् कर्मफलत्यागः। ध्यानात् कर्मफलत्यागः। ध्यानात् कर्मफलत्यागः। त्यागाच्छान्तिरनन्तरम्। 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 श्रेयो हि ज्ञानमभ्यासात्। ज्ञानाध्यानं विशिष्यते। ध्यानात् कर्मफलत्यागः। त्यागाच्छान्तिरनन्तरम्। श्रेयो हि ज्ञानमभ्यासात्। ज्ञानाध्यानं विशिष्यते। ध्यानात् कर्मफलत्यागः। त्यागाच्छान्तिरनन्तरम्। श्रीकृष्णार्पणमस्तु।